ब्रह्मवतिष्ठसंवत्सराणां स्वस्ति श्री विश्वावसुनाम संवत्सरे दक्षिणायनऋतौ भद्रपदमासे कृष्णपक्षे पंचम्यां संवासरे नक्षत्रे योगे बृहस्पतिवासरे नक्षत्रे योगे शुभकर्णयोगं शुभतिथौ स्टार्ट श्री परमेश्वर प्रीत्यर्थम श्रीनाम्याः आयुष्याभिवृद्ध्यर्थम् अंगिरगोत्रस्य अमोघर्गेणामधेयस्य मोदस्य गोत्रस्य श्रीराम नामधेयस्य पूर्वाभद्रा नक्षत्रे जातस्य माधवीरता नाम्याः हास्या नाम्याः सह कुटुम्बस्य मौद्गल्यस्य गोत्रस्य जयराम नामधेयस्य सह कुटुम्बस्य गोत्रस्य किरणकुमार नामधेयस्य स्वाति नाम्याः सुहास नामधेयस्य सुहिता नाम्याः सह कुटुम्बस्य काश्यपगोत्रस्य दीप्ति नाम्याः मेघा नाम्याः आयुष्याभिवृद्ध्यर्थम् कौशिकगोत्रस्य निखिल शर्मा नामधेयस्य सह कुटुम्बस्य शीलाराजन नामधेयस्य कौशिकगोत्रस्य उत्तराषाढा नक्षत्रे मकरराशौ जातस्य राधाकृष्णमूर्ति शर्मणः धर्मपत्न्याः वृषभा नक्षत्रे वृषभराशौ जातायाः पद्मावती नाम्न्याः उत्तराभाद्रा नक्षत्रे मृगराशौ जातायाः राजशेखर शर्मणः उत्तराषाढा नक्षत्रे धनुराशौ जातायाः वैशाली नाम्न्याः वृषभा नक्षत्रे मिथुनराशौ जातस्य कृष्णकार्तिकेय शर्मा नामधेयस्य पुनर्वसु नक्षत्रे धनुराशौ जातस्य साकेत्रां शर्मा नामधेयस्य पार्थवी नाम्न्याः चित्ता नक्षत्रे कन्याराशौ जातायाः पूर्वाषाढा नक्षत्रे धनुराशौ जातस्य जगन्मोहन शर्मा नामधेयस्य रेवती नक्षत्रे मीनराशौ जातस्य चन्दना नाम्न्याः ज्येष्ठा नक्षत्रे वृषभराशौ जातायाः गौरीवरेण्या नामधेयस्य वैरणेन गोत्रस्य मखा नक्षत्रे सिंहराशौ जातस्य सुनील नामधेयस्य वृषभा नक्षत्रे मिथुनराशौ जातायाः श्रीनाम्न्याः उत्तरफल्गुनी नक्षत्रे कन्याराशौ जातायाः प्रतुल्या नाम्न्याः उत्तराषाढा नक्षत्रे मकरराशौ जातस्य विहान नामधेयस्य उत्तराषाढा नक्षत्रे मकरराशौ जातस्य नागराजुरायुडु नामधेयस्य मूला नक्षत्रे धनुराशौ जातायाः सुधा शारदा नाम्न्याः सह कुटुम्बस्य काश्यपगोत्रस्य विसा आदित्यराम नामधेयस्य भ्रमराम्बा नाम्न्याः कुमारस्य वेंकटप्रमोद नामधेयस्य पश्चिमी नक्षत्रे जातस्य वेंकटश्रीलक्ष्मी नाम्न्याः विशाखा नक्षत्रे जातायाः श्रीवेंकटविष्णु नामधेयस्य श्रीवेंकटवैष्णवी नाम्न्याः श्रीवत्सगोत्रस्य अनन्तव्यास नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य वेंकटदीप्ति नाम्न्याः व्यास नामधेयस्य आयुष्याभिवृद्ध्यर्थम् वसुपनीटिगोत्रस्य सौम्यकृष्ण नामधेयस्य श्रीकांत उडेला नामधेयस्य काश्यपगोत्रस्य रामानुजगोत्रस्य सुमन नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य चित्ता नक्षत्रे कन्याराशौ जातायाः प्रशांति नाम्न्याः उत्तरफल्गुनी नक्षत्रे सिंहराशौ जातायाः संजना नाम्न्याः शततारा नक्षत्रे कुंभराशौ जातस्य सिद्धार्थ नामधेयस्य सह कुटुम्बस्य आयुष्याभिवृद्ध्यर्थम्
मदनोळगोत्रस्य वीरे मृगशिरानक्षत्रे जातस्य वीरेश नामधेयस्य उत्तराषाढानक्षत्रे जाताजाः वाणी नाम्न्याः ज्येष्ठानक्षत्रे जाताजाः इशिकारेड्डी नाम्न्याः पुलिगोळगोत्रस्य सचिन्नामधेयस्य सह कुटुम्बस्य कोण्डेसगोत्रस्य राघवशर्मनामधेयस्य कामेश्वरी नाम्न्याः वेङ्कटराममोहन् नामधेयस्य पद्मावती नाम्न्याः श्रीदेवी नाम्न्याः सह कुटुम्बस्य वेङ्कटसत्यराघवेन्द्रराव नामधेयस्य लक्ष्मी सौजन्या नाम्न्याः वेङ्कटसायि श्रीका नामधेयस्य नागमणि नाम्न्याः श्रीरामकृष्णचैतन्य नामधेयस्य मूलानक्षत्रे धनुराशो जातस्य कृत्तिकानक्षत्रे जाताजाः अरुणा नाम्न्याः वेङ्कटसायि श्रीका नाम्न्याः उत्तराभाद्रानक्षत्रे मीनराशो जातस्य श्रीधन्नामधेयस्य अश्विनी साजि सुधा प्रद्युम्ना नामधेयस्य अश्विनी नक्षत्रे मेषराशो जातस्य लक्ष्मी सौजन्या नामधेयस्य चतारा नक्षत्रे कुंभराशो जातस्य वेङ्कटसाजु सुधा श्रीनिका नाम्न्याः पुब्बा नक्षत्रे सिंहराशो जाताजाः साजु सुधा अनिरुद्ध नामधेयस्य आद्रा नक्षत्रे मिथुनराशो जाताजाः रम्यस्वाती नाम्न्याः चित्ता नक्षत्रे राशो जाताजाः हरिराघवेन्द्र श्रीजित् नामधेयस्य उत्तराषाढानक्षत्रे मकरराशो जाताजाः कृष्णवेणम्मा नाम्न्याः भरणी नक्षत्रे मेषराशो जातस्य उथनकुलगोत्रस्य साईकिरन् नामधेयस्य सह कुटुम्बस्य लक्ष्मीप्रसन्ना नाम्न्याः घण्टकुलगोत्रस्य लक्ष्मीप्रसन्ना नाम्न्याः सह कुटुम्बस्य अरवेल्लिगोत्रस्य कमण्डला नामधेयस्य साई वेङ्कटनाम्न्याः सह कुटुम्बस्य साई वेङ्कटनामधेयस्य सह कुटुम्बस्य कुमरोळ्ळगोत्रस्य श्रियारेड्डी शेरी नाम्न्याः सह कुटुम्बस्य पुवलगोत्रस्य गिरीश रेड्डी नामधेयस्य मूलानक्षत्रे जातस्य लता नाम्न्याः मूलानक्षत्रे जाताजाः साई संतोष नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य सह कुटुम्बस्य रेचर्लगोत्रस्य साहिनी नाम्न्याः रेचर्लगोत्रस्य साहिनी नाम्न्याः पूर्वाभाद्रानक्षत्रे पूर्वाभाद्रानक्षत्रे जाताजाः अनुराग नामधेयस्य जनिष्ठानक्षत्रे जातस्य सह कुटुम्बस्य कौण्यस्य गोत्रस्य शिवकान्त नामधेयस्य आर्यन् नामधेयस्य सह कुटुम्बस्य आबालगोत्रस्य उत्तराभाद्रानक्षत्रे जातस्य अर्जुन रेड्डी नामधेयस्य रोहिणी दित्या रेड्डी नाम्न्याः रेवती नक्षत्रे जातस्य अद्वैत नामधेयस्य स्वाति नक्षत्रे जाताजाः दीक्षिता नाम्न्याः सह कुटुम्बस्य मार्कण्डेय गोत्रस्य राजेश्वर नाम्न्या आंचा नाम्न्याः राजेश्वर नामधेयस्य हेमबिन्दु नाम्न्याः सात्विक नामधेयस्य श्रेया नाम्न्याः सह कुटुम्बस्य परमशिवगोत्रस्य प्रवीण नैर्नामधेयस्य रेवती नक्षत्रे जातस्य पूर्वाभाद्रा नक्षत्रे जाताजाः माधुरी नाम्न्याः अक्षिता नाम्न्याः पुनर्वसु नक्षत्रे जाताजाः रतसगोत्रस्य श्रीकान्त नामधेयस्य लावण्या नाम्न्याः अक्षयी नामधेयस्य अनन्या नाम्न्याः सह कुटुम्बस्य श्रीवत्सगोत्रस्य माधवराव नामधेयस्य श्रीलक्ष्मी नाम्न्याः श्रीकान्त नामधेयस्य माधवी नाम्न्याः सह कुटुम्बस्य भारद्वाजसगोत्राजाः चिन्मयी कृष्णा नाम्न्याः रेवती नक्षत्रे जाताजाः रोहिणी नक्षत्रे जातस्य वेङ्कटरविनाथ गुण्डुगोल नामधेयस्य
अश्विनी नक्षत्रे जाताजाः श्रुतिश्रीविद्यानाम्न्याः हरितसगोत्राजाः वसन्तलक्ष्मीनाम्न्याः सह कुटुम्बस्य व्यासावलिगोत्रस्य सीवी नरसिंहन्नामधेयस्य धनुराशौ जाताजाः उत्तराषाढानक्षत्रे मकरराशौ जाताजाः सुनीतानाम्न्याः काकर्लगोत्रस्य ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य नितीशनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशौ जाताजाः भावनानाम्न्याः स्वातिनक्षत्रे जातस्य अभिराम नामधेयस्य काकर्लगोत्रस्य कर्काटकराशौ जातस्य रेवती नक्षत्रे जातस्य अर्जुन रेड्डी नामधेयस्य पीपालगोत्रस्य आश्लेषा नक्षत्रे कर्काटकराशौ जातस्य गणेश नामधेयस्य उत्तराषाढा नक्षत्रे मीनराशौ जाताजाः संजना नाम्न्याः पैडिपालगोत्रस्य विश्वकेशव नामधेयस्य गीतिका नाम्न्याः वेंकट सायराज श्रीनाथ श्रीतन्नामधेयस्य रत्नकुमारी नाम्न्याः अय्यबार्लगोत्रस्य राजनरेन्नामधेयस्य शेषभारती नाम्न्याः सह कुटुम्बस्य कुमरोल्लगोत्रस्य श्रियारेड्डी शेरी नाम्न्याः सह कुटुम्बस्य कौशिकसगोत्रस्य राजगोपालाचार्युलु नामधेयस्य विशाखानक्षत्रे तुलाराशौ जातस्य उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य सन्तोषकुमारी नाम्न्याः मृगशिरानक्षत्रे मिथुनराशौ जातस्य आनन्दवर्धन नामधेयस्य सुततारानक्षत्रे कुम्भराशौ जाताजाः श्रीलक्ष्मी श्रीजा नाम्न्याः चित्तानक्षत्रे तुलाराशौ जाताजाः श्रीकीर्तिवर्धन नामधेयस्य सह कुटुम्बस्य भरणी नक्षत्रे मेषराशौ जाताजाः मंगतायारू नाम्न्याः सह कुटुम्बस्य यालिशाट्लगोत्रस्य रमेश गुप्ता नामधेयस्य लक्ष्मी नाम्न्याः श्रीनाथ गुप्ता नामधेयस्य कल्पना नाम्न्याः यशस्विनी नाम्न्याः तेजस्विनी नाम्न्याः श्रीकांत गुप्ता नामधेयस्य सरस्वती नाम्न्याः गायत्री नाम्न्याः हिमजा नाम्न्याः सह कुटुम्बस्य रामानुजगोत्रस्य कुसुमा नाम्न्याः प्रताप नामधेयस्य विष्णु नामधेयस्य सह कुटुम्बस्य कौशिकसगोत्रस्य शिवरामकृष्ण नामधेयस्य राजेश्वरी नाम्न्याः शारदी नामधेयस्य रम्या नाम्न्याः साकेत्साय नामधेयस्य आराध्या नाम्न्याः श्रीनिवास नामधेयस्य प्रेतम नाम्न्याः अथर्वनामधेयस्य सह कुटुम्बस्य हरितसगोत्रस्य वेंकटरविकुमार नामधेयस्य राधारमणी नाम्न्याः वेंकटशेषसत्य कृतादित्य नामधेयस्य सह कुटुम्बस्य हर्षवर्धन नाम काश्यपसगोत्रस्य हर्षवर्धन नामधेयस्य अश्विनक्षत्रे मीनराशौ जातस्य पूर्वनक्षत्रे जाताजाः सिंहराशौ जाताजाः पद्मजा नाम्न्याः अश्विनक्षत्रे मीनराशौ जाताजाः शिवप्रिया नाम्न्याः चित्तानक्षत्रे तुलाराशौ जाताजाः वेदप्रजा वर्षिणी नाम्न्याः सह कुटुम्बस्य काश्यवल्लभगोत्रस्य श्रीलक्ष्मी सौम्या नाम्न्याः वृश्चिकराशौ ज्येष्ठानक्षत्रे वृषराशौ जाताजाः सह कुटुम्बस्य आत्रेयसगोत्रस्य उत्तराषाढानक्षत्रे धनुराशौ जातस्य कवर्द्यकुमार शर्मा नामधेयस्य सह कुटुम्बस्य आत्रेयसगोत्रस्य विजयकृष्णा नामधेयस्य रोहिणी नक्षत्रे जातस्य श्रावणी नाम्न्याः श्रवणानक्षत्रे जातस्य कुत्ससगोत्रस्य गोत्राजाः वसुन्धरादेवी नाम्न्याः सह कुटुम्बस्य शावरनन्दकिशोर नामधेयस्य कौण्डिन्यसगोत्रस्य अभिमान्यगोत्रस्य अर्धं राघवलो नामधेयस्य
पारिजातानाम्न्याः बुधनकुलगोत्रस्य मणिकण्ठानामधेयस्य सहकुटुम्बस्य रम्भालगोत्रस्य रामकृष्णारेड्डी गीतारेड्डीनाम्न्याः जयकृष्णानामधेयस्य फणिकृष्णानामधेयस्य सहकुटुम्बस्य मार्कण्डेयगोत्रस्य श्रीनिवासनामधेयस्य माधुरीनाम्न्याः रश्मितानाम्न्याः अश्मितानाम्न्याः वसिष्ठगोत्रस्य वेङ्कटश्रीरामसुब्बराजनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशौ जातस्य पुनर्वसुनक्षत्रे जातायाः वेङ्कटशारदामाधवी स्वर्णलतानाम्न्याः धनञ्जयगोत्रस्य उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य वेङ्कटपतिराजनामधेयस्य सहकुटुम्बस्य कुमरोळगोत्रस्य श्रिजारेड्डी नामधेयस्य सहकुटुम्बस्य कौण्डन्यसगोत्रस्य गोपालकृष्णराजनामधेयस्य नागलक्ष्मीनाम्न्याः अजयकुमारनामधेयस्य नीलिमानाम्न्याः अन्वेषनामधेयस्य अश्वितानाम्न्याः जयवांशनामधेयस्य सहकुटुम्बस्य कौशिकसगोत्रस्य वेङ्कटवीरराघवाचार्युलो नामधेयस्य सौन्दर्यलक्ष्मीनाम्न्याः मङ्गागायत्रीनाम्न्याः अभिरामनामधेयस्य श्रीनिवासवंशीकृष्णनामधेयस्य प्रणीतानाम्न्याः अर्जुननामधेयस्य सहकुटुम्बस्य वीरङ्कुलगोत्रस्य श्रेषानक्षत्रे जातस्य वीरराघवचौधनामधेयस्य अनुराधानक्षत्रे जातायाः सौभाग्यलक्ष्मीनाम्न्याः मूलानक्षत्रे जातस्य फणिकृष्णचौधनामधेयस्य स्वाधीनक्षत्रे जातायाः ऋतूनाम्न्याः मूलानक्षत्रे जातायाः योग्यानाम्न्याः हस्तानक्षत्रे जातायाः पूर्णिकानाम्न्याः तङ्गिलगोत्रस्य अपभरणीनक्षत्रे जातस्य विजयेन्द्रचौधनामधेयस्य पूर्वाषाढानक्षत्रे कृष्णप्रजानाम्न्याः श्रवणानक्षत्रे जातस्य द्रविडानाम्न्याः श्रवणानक्षत्रे जातस्य वीरनामधेयस्य वल्लट्लगोत्रस्य मृगशिरानक्षत्रे जातस्य वंशी विवेकचन्द्रनामधेयस्य शततारानक्षत्रे जातायाः कृष्णमल्लीनाम्न्याः सहकुटुम्बस्य वल्लट्लगोत्रस्य निमिषानाम्न्याः रामकुमारनामधेयस्य माधवीनाम्न्याः वत्सपालगोत्रस्य दिनेशरेड्डिनामधेयस्य कमलानाम्न्याः कामिल्लगोत्रस्य अरविन्दरेड्डिनामधेयस्य सौन्दर्यानाम्न्याः सहितानाम्न्याः सहस्रानाम्न्याः आबालगोत्रस्य अर्जुनरेड्डिनामधेयस्य दित्यानाम्न्याः अद्वैतनामधेयस्य दीक्षितानाम्न्याः सहकुटुम्बस्य काशीगोत्रस्य वशिष्ठगोत्रस्य स्वातिनक्षत्रे जातस्य वेङ्कटश्रीकृष्णरघुनाथराजनामधेयस्य अनुराधानक्षत्रे जातायाः श्रीदेवीनाम्न्याः कृत्तिकानक्षत्रे जातस्य आञ्जनेय अरुणकुमारवर्मनामधेयस्य पुनर्वसुनक्षत्रे जातायाः प्रत्यूषानाम्न्याः उत्तराभाद्रानक्षत्रे जातायाः श्रीसायश्रीनाम्न्याः मृगशिरानक्षत्रे जातस्य कार्तिकवर्मनामधेयस्य उत्तरानक्षत्रे जातायाः प्रत्यूषादेवीनाम्न्याः श्रवणानक्षत्रे जातायाः श्रीवल्लीसरोजिनी आद्यानाम्न्याः कौण्डन्यसगोत्रस्य उदयभास्करनामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य पूर्वभृगनक्षत्रे जातायाः ललितानाम्न्याः शततारानक्षत्रे कुम्भराशौ जातस्य कार्तिकेय प्रणीतनामधेयस्य चित्तानक्षत्रे तुलाराशौ जातस्य श्रीकर अनिकेतनामधेयस्य सहकुटुम्बस्य आनन्दमोहन्नामधेयस्य भरणीनक्षत्रे जातस्य अभिनवभारद्वाजसगोत्रस्य श्रीसायवेङ्कटश्रीशिव जगन्नाथसूर्यमनोज कृष्णकार्तिकेय अभिनव भरद्वाजनामधेयस्य रवीन्द्रदक्षिणामूर्तिनामधेयस्य कृष्णगोत्रस्य सोमेन्द्रनामधेयस्य अरुणानाम्न्याः दिशानाम्न्याः अजितनामधेयस्य सहकुटुम्बस्य पराशरगोत्रस्य रविशङ्करशर्मानामधेयस्य उमाकल्याण स्वरूपशर्मनामधेयस्य हिमानी अनन्यानाम्न्याः गौतमसगोत्रस्य श्रीवत्सशर्मणः श्रीशासमन्यो नामधेयस्य भारद्वाजगोत्रस्य राजेन्द्रनामधेयस्य गायत्रीनाम्न्याः सायि मनप्रीतनामधेयस्य सायुश्री हंसकानाम्न्याः कनकदुर्गानाम्न्याः पैडिपालगोत्रस्य श्रीकान्तनामधेयस्य
कन्या श्रीकांत नामधेयस्य जव्वाजी श्री गीतावाणी नाम्न्याः षण्मुख सूर्य श्रीराम सायनीश नामधेयस्य सकुटुम्बस्य पुनगशलगोत्रस्य सुनील कुमार नामधेयस्य स्वप्ना नाम्न्याः स्वप्निल नामधेयस्य श्रीनिल नामधेयस्य सकुटुम्बस्य मार्कंडेय गोत्रस्य श्रीनिवास नामधेयस्य माधुरी नाम्न्याः रश्मिका नाम्न्याः अश्मिता नाम्न्याः सकुटुम्बस्य रेगिल्ल भारद्वाज गोत्रस्य सुब्रह्मण्यन नामधेयस्य उमा सूर्यकुमारी नाम्न्याः सत्यसाज शिवराम प्रसाद राव नामधेयस्य श्यामला नाम्न्याः दक्षिणामूर्ति रवींद्र दक्षिणामूर्ति नामधेयस्य सौजन्या नाम्न्याः भारद्वाज गोत्रस्य करुणेश गोत्रस्य शांति दुर्गा विजय लक्ष्मी नाम्न्याः हरितस सकुटुम्बस्य हरितस गोत्रस्य प्रसन्न कुमार नामधेयस्य उमा नाम्न्याः लक्ष्मण अरविंद शर्मा नामधेयस्य अनन्या नाम्न्याः सकुटुम्बस्य भारद्वाज गोत्रस्य साज अन्नपूर्णा नागकृष्ण ज्योत्स्ना नाम्न्याः सकुटुम्बस्य माशान्तकुलगोत्रस्य शिवराम प्रसाद राव नामधेयस्य कन्या नाम्न्याः रमादेवी नाम्न्याः संदीप नामधेयस्य मालती नाम्न्याः तान्वी नाम्न्याः श्रीकृति नाम्न्याः सकुटुम्बस्य पापल्लगोत्रस्य अनिल कुमार नामधेयस्य परिमला नाम्न्याः निवेश नामधेयस्य लक्की नामधेयस्य लक्की युवन नामधेयस्य सकुटुम्बस्य भारद्वाज गोत्रस्य सत्यसाज शिवराम प्रसाद नामधेयस्य साजश्री सिद्धा नाम्न्याः सकुटुम्बस्य उमामहेश्वरराव नामधेयस्य मूला नक्षत्रे जातस्य अनुराधा नक्षत्रे अनुराधा नक्षत्रे जातस्य शशिकिरण नामधेयस्य कृतिका नाम्न्याः अनुराधा नाम्न्याः शिवगोत्रस्य उमामहेश्वरराव नामधेयस्य मूला नक्षत्रे जातस्य पूर्वभृ नक्षत्रे जातायाः अनुराधा नाम्न्याः आर्द्रा नक्षत्रे जातस्य शशिकिरण नामधेयस्य कृतिका नाम्न्याः कन्याकलगोत्रस्य जगदीश नामधेयस्य अनुराधा नक्षत्रे जातायाः पैडबालगोत्रस्य रंजित नामधेयस्य मखा नक्षत्रे जातायाः मधुरी नाम्न्याः हितेन्द्र कार्तिकेय अभिराम नामधेयस्य लक्ष्मी वैष्णवी रिधिमा नाम्न्याः सकुटुम्बस्य ऋतसगोत्रस्य विजयलक्ष्मी नाम्न्याः नरसिंहमूर्ति नामधेयस्य माधवी हिमबिन्दु नाम्न्याः अभिजा नाम्न्याः अनन्या नाम्न्याः सकुटुम्बस्य गणेशगोत्रस्य प्रसन्ना चैतन्य नामधेयस्य सकुटुम्बस्य श्रीवत्सगोत्रस्य ब्रह्मणवन गणेश नामधेयस्य तेजस्वरूप नामधेयस्य नरसिंहन नामधेयस्य सहकुटुम्बस्य शिवत्सगोत्रस्य शंकर नारायणन नामधेयस्य लक्ष्मी नाम्न्याः सच्चिदन नामधेयस्य सहकुटुम्बस्य भारद्वाजसगोत्रस्य वंशी नामधेयस्य भरणि मधुमिता नाम्न्याः सकुटुम्बस्य मुद्रणगोत्रस्य मधुसूदनरेड्डी नामधेयस्य प्रणति नाम्न्याः सकुटुम्बस्य काश्यपगोत्रस्य रघुरामन नामधेयस्य जयलक्ष्मी नाम्न्याः सकुटुम्बस्य सुधाकर श्रीनिवास नामधेयस्य सकुटुम्बस्य काश्यपगोत्रस्य सुब्रह्मण्यन नामधेयस्य श्रीलेखा नाम्न्याः हरितसगोत्रस्य श्रीनिवासन नामधेयस्य प्रमीला नाम्न्याः अनुराधा नाम्न्याः नंदकुमार नामधेयस्य गौतमसगोत्रस्य नवीन शीलारमणी नवीन नामधेयस्य शीलारमणी नाम्न्याः ललिता प्रज्ञा नामधेयस्य ओजस्विन् नामधेयस्य सकुटुम्बस्य धनञ्जयगोत्रस्य शशिधर नामधेयस्य प्रशान्ति नाम्न्याः बालकृष्णवंशी नामधेयस्य
कार्तिक नामधेयस्य कुटुम्बस्य भारद्वाजगोत्रस्य वेङ्कटपापय्य नामधेयस्य मीनाक्षी नाम्न्याः हरिदासगोत्रस्य ताडेपल्ली वेङ्कटसत्यानन्दन् नामधेयस्य अनुराधा नक्षत्रे जातायाः निर्मला नाम्न्याः पूर्वाषाढा नक्षत्रे जातायाः सायप्रवल्लिका नाम्न्याः रेवती नक्षत्रे जातस्य सायश्रीहर्षिणी नाम्न्याः कृत्तिका नक्षत्रे जातस्य सुब्रह्मण्य साय अर्जुन नामधेयस्य रोहितस्य गोत्रस्य सिन्धुजा शिवानी नाम्न्याः सह कुटुम्बस्य आजुष्याभिवृद्ध्यर्थं तत्तद्गोत्राणां तत्तन्नामधेयानां सर्वेषां यजमानानाम् आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् गौतमसगोत्रस्य आर्द्रानक्षत्रे मिथुनराशौ जातस्य नागेन्द्रप्रसादनामधेयस्य धर्मपत्न्याः श्रीदेवी नाम्न्याः पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातायाः पूर्वाषाढानक्षत्रे धनुराशौ जातायाः वेङ्कटनागभविष्या नाम्न्याः उत्तरफल्गुनी नक्षत्रे कन्याराशौ जातायाः साजुश्रीकीर्ति नाम्न्याः गौतमसगोत्रायाः सीतम्मा नाम्न्याः माणिक्यरावशर्मणः काश्यपगोत्रस्य उत्तराभाद्रा नक्षत्रे कुम्भराशौ जातस्य सुजाता माधवी नाम्न्याः विजयेन्द्र कृष्ण यशोवर्धन नामधेयस्य गौतमसगोत्रस्य तद्गोत्राणां तन्नामधेयानां सर्वेषां यजमानानाम् आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं भगवती भगवच्चरणारविन्दयोः अचञ्चलभक्तितात्पर्यसिद्ध्यर्थं सर्वकाल सर्वावस्थासु भगवद्रक्षाप्राप्तिद्वारा कुटुम्बरक्षा गृहरक्षा धनधान्यरक्षा वाहनरक्षा व्यवहाररक्षा इत्यादि सकलविधरक्षाप्राप्त्यर्थम् असमृद्धिरूपिण्याः अलक्ष्म्याः निःसरणपूर्वकं त्यागभोगार्ह धनलक्ष्मी नित्यनिवाससिद्ध्यर्थं धनकनकवस्तुवाहनादि सकल संपत् समृद्ध्यर्थं श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्याः चण्डिकायाः परमानुग्रह प्रसाद सिद्ध्यर्थं आदित्यात्मक श्री रुद्र प्रीत्यर्थं महारुद्रसेत शतचण्डी यागाख्ये कर्मणि यागकैङ्कर्याख्यं कर्म करिष्ये तेन परमेश्वरं प्रीणयामि।